ॐ श्रीगणेशाय नमः। अथ श्रीशिवमहापुराणे प्रथमायां विद्वेश्वरसंहितायाम् अथ द्वितीयोऽध्यायः। सूत उवाच। साधुपृष्ठं साधवो वस्त्रैलोक्यहितकारकं गुरुं स्मृत्वा भवत्स्नेहाद्वक्ष्ये तच्छृणुतादरात्। वेदान्तसारसर्वस्वं पुराणं चैवमुत्तमं सर्वाधोयुधो द्वारकरं परत्र परमार्थदम् अखिल कलिकल्मषविध्वंसि यस्मिच्छिव यशः परं विजृम्भते सदा विप्राश्चतुर्वर्गफलप्रदं तस्याध्ययनमात्रेण पुराणस्य द्विजोत्तमा सर्वोत्तमस्य शैवस्य ते यास्यन्ति सुसद्गतिं तावद्विजृम्भते पापं ब्रह्महत्या पुरःसरं यावच्छिव पुराणं हि नोदेष्यति जगत्यहो तावत् कलिमहोत्पाता सच्चरिष्यन्ति निर्भया यावच्छिव पुराणं हि नोदेष्यति जगत्यहो तावत् सर्वाणि शास्त्राणि विवदन्ते परस्परं यावच्छिव पुराणं हि नोदेष्यति जगत्यहो तावत् स्वरूपं दुर्बोद्धं शिवस्य महतामपि यावच्छिव पुराणं हि नोदेष्यति जगत्यहो तावद्धमभटा क्रूराः सच्चरिष्यन्ति निर्भया यावच्छिव पुराणं हि नोदेष्यति जगत्यहो तावत् सर्वपुराणानि प्रगर्जन्ति महीतले यावच्छिव पुराणं हि नोदेष्यति जगत्यहो तावत् सर्वाणि तीर्थानि विवदन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति जगत्यहो तावत् सर्वे मुधामन्त्री विवदन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति महीतले तावत् सर्वाणि क्षेत्राणि विवदन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति महीतले तावत् सर्वाणि पीठानि विवदन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति महीतले तावत् सर्वाणि दानानि विवदन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति महीतले तावत् सर्वे च ते देवा विवदन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति महीतले तावत् सर्वे च सिद्धान्ता विवदन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति महीतले अस्य शैव पुराणस्य कीर्तनश्रवणाद् द्विजा फलं वक्तुं न शक्नोमि कात्सर्येण मुनिसत्तमा तथापि तस्य माहात्म्यं वीक्ष्य किञ्चित्तु वोन्नधा चित्तमाधाय शृणुत व्यासेनोक्तं पुरा मम एतत् शिवपुराणं हि श्लोकं श्लोकार्धमेव च यः पठेद्व भक्ति संयुक्तः स पापान्मुच्यते क्षणात् एतत् शिवपुराणं हि यः प्रत्यह मतन्द्रितः यथाशक्ति पठेद्भक्त्या स जीवन्मुक्त उच्यते एतत् शिवपुराणं हि यो भक्त्यार्चयते सदा दिने दिनेष्वमेधस्य फलं प्राप्नोत्स्य संशयम् एतत् शिवपुराणं यः साधारणपदेच्छया अन्यतः शृणुयात सोऽपि मत्तो मुच्यते पातकात् एतत् शिवपुराणं यो नमस्कुर्याद्दूरतः सर्वे देवार्चनफलं स प्राप्नोति न संशयः एतत् शिवपुराणं वे
कि लिखित्वा पुस्तकं स्वयं यो दद्धाच्छिव भक्तेभ्य अस्त्यस्य पुण्यफलं शृणु अधीतेषु च शास्त्रेषु वेदेषु व्याकृतेषु च यत्फलं दुर्लभं लोके तत्फलं तस्य सम्भवेत् एतच्छिव पुराणं हि चतुर्दश्यामुपोषितः शिवभक्तसभायां यो व्याकरोति स उत्तमः प्रत्यक्षरं तु गायत्री पुरश्चार्यफलं लभेत् इह भुक्त्वाखिलान् कामानन्ते निर्वाणतां व्रजेत उपोषितचतुर्दश्यां रात्रौ जागरणान्वितः यः पठेत् शृणुयाद्वापि तस्य पुण्यं वदाम्यहं कुरुक्षेत्रादिनिखिल पुण्यतीर्थेष्वनेकशः आत्मतुल्यधनं सूर्य ग्रहणे सर्वतोमुखे विप्रेभ्यो व्यासमुख्योभ्यो दत्त्वा यत्फलमंश्नुते तत्फलं सम्भवेत् तस्य सत्यं सत्यं न संशयः एतत् शिवपुराणं हि गायते योऽप्यहर्निशम् आज्ञां तस्य प्रतीक्षेरन् देवा इन्द्रपुरोगमाः एतत् शिवपुराणं यः पठश्रुवन् हि नित्यशः अधकरोति सत्कर्म तत्कोटिगुणितं भवेत् समाहितः पठेदस्तु तत्र श्रीरुद्रसंहितां स ब्रह्मदोऽपि पूतात्मा त्रिभिरेव दिनैर्भवेत् तां रुद्रसंहितां यस्तु भैरवप्रतिमान्तिके त्रिः पठेत् प्रत्यहं मौनी स कामानखिल्लाभेत् तां रुद्रसंहितां यस्तु सम्पथेष्वटबिल्वयो प्रदक्षिणां प्रकुर्वाणो ब्रह्महत्या निवर्तते कैलाससंहिता तत्र ततोऽपि परमा स्मृता ब्रह्मस्वरूपिणी साक्षात् प्रणवार्थप्रकाशिका कैलाससंहितायास्तु माहात्म्यं वेति शङ्करः कृत्स्नं तदर्ध्वव्यासश्च तदर्ध्ववेदम्यहं द्विजः तत्र किञ्चित् प्रवक्ष्यामि कृत्स्नं वक्तुं न शक्यते यज्ञात्वा तत्क्षणाल्लोकश्चित्तशुद्धिमवाप्नुयात् न नाशयति यत्पापं सा रौद्रीसंहिता द्विजः तन्न पश्याम्यहं लोके मार्गमाणोऽपि सर्वदा शिवेनोपनिषस्तिन्धु मन्थनोत्पादितां मुदा कुमारा यार्पितां तां वै सुधां पीत्वामरो भवेत् ब्रह्महत्यादिपापानां निष्कृतिं कर्तुमुद्धतः मासमात्रं संहितां पठित्वा मुच्यते ततः दुष्प्रतिग्रहदुर्भोज्य दुरालापादिसम्भवं पापं सकृत्कीर्तनेन संहिता सा विनाशयेत् शिवालये बिल्ववने संहितां तां पठेतु यः स यत्फलमवाप्नोति तद्वाचोऽपि न गोचरे संहितां तां पठन् भक्त्या यः श्राद्धे भोजयेद्द्विजन तस्य ये पितरः सर्वे यान्ति शम्भोः परं पदं चतुर्दश्यां निराहारो यः पठेत् संहितां च तां बिल्वमूले शिवः साक्षात् स दैवेश्च प्रपूज्यते अप्यन्याः संहितास्तत्र सर्वकामफलप्रदा उभे विशिष्टे विज्ञेये लीलाविज्ञानपूरिते तदिदं शैवमाख्यातं पुराणं वेदसंहितं निर्मितं तच्छिवेनैव प्रथमं ब्रह्मसंहितं विद्वेषं च तथा रौद्रं वैनायकमथौमिकं मात्रं रुद्रेकादशकं कैलसं शतरुद्रकं कोटिरुद्रसहस्राब्दं कोटिरुद्रं तथैव च वायवीयं
धर्मसज्ञो पुराणमिति भेदतः संहिता द्वादशमिता महापुण्यतरा मताः तासां संख्यां ब्रूवे विप्रः शृणुतादरतोऽखिलं विद्वेषं दशसाहस्रं रुद्रं वैनायकं तथा ओमं मातृपुराणाख्यं प्रत्येकाष्टसहस्रकं त्रयोदशसहस्रं हि रुद्रेकादशकं द्विजा षट्सहस्रं च कैलासं शतरुद्रं तदर्ध्वकं कोटिरुद्रं त्रिगुणितमेकादशसहस्रकं सहस्रकोटिरुद्राख्यम् उदितं ग्रन्थसंख्यया वायवीयं खाब्दिशतं धर्मरविसहस्रकं तदेवं लक्षसंख्याकं शैवं संख्यया विभेदतः व्यासेन तत्तु संक्षिप्तं चतुर्विंशतिसहस्रकं शैवं तत्र चतुर्थवे पुराणं सप्तसंहितं शिवेन कल्पितं पूर्वपुराणं ग्रन्थसंख्यया षट्कोटिप्रमाणं हि पुरा सृष्टो सुविस्तृतं व्यस्तेष्टादशधा चैव पुराणे द्वापरादिषु चतुर्लक्षेण संक्षिप्ते कृते द्वैपायनादिभिः प्रोक्तं शिवपुराणं हि चतुर्विंशतिसहस्रकं श्लोकानां संख्यया सप्तं संहितं ब्रह्मसंहितं विद्वेश्वराख्य तत्रार्ध रौद्रिज्ञेया द्वितीयिका तृतीया शतरुद्राख्य कोटिरुद्रा चतुर्थिका पंचमी चैव मौम्याख्या ब्रह्मतुल्यं सर्वोपरि गतिप्रदम् एतत् शिवपुराणं हि सप्तसंहितमादरात् परिपूर्ण पठेदस्तु स जीवन्मुक्त उच्यते श्रुति स्मृति पुराणेति हासागमशतानि च एतत् शिवपुराणस्य नार्हन्यल्लपां कलामपि शैवं पुराणममलं शिवकीर्तितं तद्व्यासेन शैवप्रवणेन च सद्गृहीतम सदक्षेपतः सकलजीवगुणोपकारं तापत्रयज्ञमतुलं शिवदं सतां हि विकेतवो धर्म इह प्रगीतो वेदान्ति विज्ञानमयः प्रधानः अमत्सरान्तर्बुद्धवे धवस्तु सत्स क्लुप्नं त्रोधत्रि वर्गयुक्तम शैवं पुराणतिलकं खलु सत्पुराणं वेदान्तवेदविलस्पर वस्तुगीतम यो वे पठेश्च शृणुयात परमादरेण शम्भुप्रियः स हि लभेत् परमां गतिं वै इति श्रीशिवमहापुराणे प्रथमायां विद्वेश्वरसंहितायां मुनिप्रश्नोत्तरवर्णनं नाम द्वितीयोऽध्यायः। ॐ नमः शिवाय। शिवजी सदा सहाय। ॐ नमः शिवाय। गुरुजी सदा सहाय। जय गुरुजी।